परार्थानुमाने ये पञ्चावयवाः सन्ति तेषु प्रतिज्ञा इति एकः अवयवः, तस्य एकं लक्षणं गादाधर्यां चिन्तितमस्ति, तद् वदामि। लक्षणं कृतं लिङ्गाविषयक लिङ्गिविषयक वाक्यार्थज्ञानजनक जनक न्यायावयववाक्यत्वम् इति लक्षणं कृतं। तत्र पूर्वं लक्षणे लिङ्गाविषयकत्वम् इति ज्ञाने विशेषणं वर्तते। तत् लिङ्गम् इत्युक्तौ हेतुः, तद् अविषयकं यत् लिङ्गिविषयकं। लिङ्गि इत्युक्तौ लिङ्गम् अस्य अस्ति इति व्युत्पत्त्या लिङ्गपदोत्तरं णिनि प्रत्ययः, तस्य सः अस्य अस्ति इति अयं लिङ्गी इत्यनेन साध्यं बुध्यते। तर्हि साध्यविषयकञ्च यद् ज्ञानं तज्जनकं यत् जनकः यः न्यायावयवः। अत्र जनक इत्यस्य तादृश लिङ्गाविषयक लिङ्गिविषयक ज्ञानजनक यत्किञ्चित् ज्ञानीय वर्णत्वव्यापकसमुदायत्वम् इत्यर्थः स्वीकर्तव्यः। एवञ्च अवयवत्वम् इत्यनेन न्यायत्वाश्रयत्वे सति उभयघटकभागद्वया घटितत्वम् इति विवक्षणीयम्। अत्र जनकपदस्य जनक यत्किञ्चित् ज्ञानीय वर्णत्वव्यापकसमुदायत्वम् इत्यर्थपर्यन्तं वाक्ये इति पदेन लभ्यते इति वक्तुं शक्यते। अत्र न्यायावयवत्वे न्यायान्तर्गतत्वं बहिर्भूतवाक्यस्य वारणार्थम् आवश्यकम्, एवञ्च वर्णत्वव्यापकसमुदायत्वम् इति एकदेशस्य वारणार्थम् आवश्यकं। तर्हि प्रतिज्ञाद्यघटकत्वनिवेशस्य आवश्यकता न वर्तते। एवं इदानीं लिङ्गाविषयकत्वम् इति यदि दलं न स्यात् तथा सति लिङ्गिविषयक ज्ञानजनक न्यायावयववाक्यत्वम् इति लक्षणं भवेत्। तथा सति निगमनमात्रस्यापि लिङ्गिविषयकज्ञानजनकत्वात् अतिव्याप्तिः। अतः तद्वारणार्थं लिङ्ग उदाहरणेपि सामान्ये अतिव्याप्तिर्न भवति, अतः निगमनमात्रे अतिव्याप्तिः वर्णयितुं शक्यते इति तद्वारणार्थं लिङ्गाविषयकत्वम् इति दातव्यं। निगमनादीनां तु लिङ्गविषयकबोधजनकत्वमेव वर्तते इति कृत्वा अतिव्याप्तिर्न भवति इति। तावतापि अतिव्याप्तिवारणेपि अव्याप्ति तथा सति अव्याप्तिः स्यात्। लिङ्गाविषयकत्वम् इत्युक्ते लिङ्गोपधानमते लिङ्गविषयकत्वम् इष्यते न वा प्रतिज्ञायां? लिङ्गोपधानमते प्रतिज्ञायाः प्रतिज्ञाजन्यबोधस्य लिङ्गविषयकत्वम् इष्यते वा न वा? धूमवान् पर्वतो वन्यमान् धूमवान् पर्वतो वन्यमान् इति प्रतिज्ञा न भवति। अनुमितौ लिङ्गविषयकत्वम् इष्टमस्ति, प्रतिज्ञायां तु अनुमितिः यादृशी अनुमितिः अपेक्षते तादृशी प्रतिज्ञा नापेक्षते वा? नापेक्षते। परन्तु एतादृशं यदि उच्यते चेत् पूर्वं यत् लक्षणं कृतम् अनुमित्य न्यूनानतिरिक्तविषयक इति तस्य सङ्ग्रहः न भवति। तद् मया मनसि अस्ति। जनकवाक्यं पूर्वं लक्षणं कृत्वा तत् त्यक्त्वा इदानीं लिङ्गाविषयक लिङ्गविषयक इति निवेशितमस्ति। एवम् अन्यूनानतिरिक्तविषय इत्यस्यैव अयं परिष्कारः वर्तते यत् लिङ्गाविषयकत्वम् इति। तर्हि तत् परित्यागे इदं बीजम् इति वक्तुं शक्यते वा? तर्हि इदानीं तन्मतस्यापि एतद् लक्षणे ग्रहणं भवति। तर्हि निगमनादीनां तु लिङ्गविषयकबोधजनकत्वमेव अस्ति, लिङ्गाविषयकबोधस्तु न ततः जायते इति नातिव्याप्तिः। परन्तु यादृशस्थले प्रतिज्ञायामपि लिङ्गं विषयः यथा गन्धवती इतरेभ्यो भिद्यते गन्धात् इति स्थले अव्याप्तिः स्यात्। तत्र यः प्रतिज्ञाजन्यः बोधः तस्य पर्वतो वन्यमान् धूमाद् इति स्थले यत् प्रतिज्ञावाक्यं तज्जन्ये बोधे तु लिङ्गं विषयः न भवति, पर्वतो वन्यमान् इत्याकारकमस्ति इति कृत्वा। परन्तु गन्धवती इतरेभ्यो विद्यते इत्यत्र तु गन्धरूपः यः हेतुः सः पक्षकुक्षिप्रविष्टः इति कृत्वा तस्यापि पक्षतावच्छेदकतया भानं जायते। एवं पृथिवीत्वेन विवक्षा नास्ति, गन्धवती पृथिवी इति।
अत्रापि केवलव्यतिरेकी अयं हेतुरस्ति इति कृत्वा उपनये श्रमः भवितुं न अर्हति उद्देश्यता विवक्षायां दोषो नास्ति तथा कश्चित् प्रयोगः इति स्वीक्रियते तत्र किमस्ति गन्धवती इत्येभ्यो विद्यते इत्यत्र पक्षतावच्छेदकतया गन्धस्यापि हेतो गन्धरूपहेतोः भानात् प्रतिज्ञाजन्यबोधस्य लिङ्गविषयकत्वमेव वर्तते अविषयकत्वं नास्ति इति कृत्वा अव्याप्तिः स्यात् इति तद्वारणार्थं लिङ्गाविषयकत्वं परिष्कर्तव्यं तच्च साध्यतावच्छेदकावच्छिन्न साध्यविशिष्ट पक्षविषयता बहिर्भूतत्वेन यद् बहिर्भूताया लिङ्गविषयता तच्छून्यत्वम् इति वक्तव्यं तथा च प्रतिज्ञाजन्यः यः बोधः तत्र यदि साध्यतावच्छेदकावच्छिन्न विषयता निरूपितपक्षतावच्छेदकावच्छिन्न विषयतान्तर्भूततया यदि हेतुविषयता अस्ति चेत् श्रमः नास्ति परन्तु बहिर्भूततया लिङ्गविषयकत्वं नापेक्षते इति गन्धवतीतरेभ्यो विद्यते इति स्थले गन्धस्य पक्षतावच्छेदकविषयतया तद् बहिर्भूतविषयता नास्ति अन्तर्भूत एव विषयता वर्तते इति कृत्वा तत्र अव्याप्तिर्न भवति इति समन्वयः एवञ्च यदि अस्ति इति कृत्वा समन्वयः भवति इदानीं यदि लिङ्गिविषयकत्वम् इति विशेषणं न दत्तं चेत् लिङ्गाविषयक ज्ञानजनकन्यायावयव वाक्यत्वम् इति लक्षणं स्यात् तथा सति उदाहरणे अतिव्याप्तिः अभावहेतुकव्यतिरेक्युदाहरणे अतिव्याप्तिर्भवति तत्र व्यतिरेक्युदाहरणे साध्यम् अथ च हेतुः न विषयः परन्तु अभावहेतुकव्यतिरेके उदाहरणपर्यन्तं कस्मादनुधावनं कृतं यथा पर्वतः धूमाभाववान् मन्यभावात् इति स्थलं स्वीकृतं लिङ्गिविषयकत्वनिवेशस्य एवं तर्हि पर्वतः धूमाभाववान् मन्यभावात् इत्यत्र यो यो धूमवान् स वन्यमान् इति व्यतिरेक्युदाहरणवाक्यं भवेत् तत्र हेतोः अभावरूपतया तदभावः इदानीं धूमरूपः वह्निरूपः भवति इति कृत्वा वह्न्यभावरूपः हेतुः उदाहरणजन्यबोधे विषयः न भवितुम् अर्हति यस्मात् तत्र वह्नेः वह्नित्वेनैव भानमस्ति न तु वन्यभावाभावत्वेन यद्यपि अत्र अपरमपि उदाहरणवाक्यं भवितुम् अर्हति तावतापि यो यो धूमवान् स वन्यमान् इति यदि उदाहरणप्रयोगश्चेत् तत्र वह्नित्वेनैव वह्नेः भानं वर्तते न तु वन्यभावाभावत्वेन इति कृत्वा वन्यभावरूपहेतोः उदाहरणजन्यबोधविषयत्वं न वर्तते इति कृत्वा लिङ्गाविषयकबोधजनकत्वं तादृश उदाहरणस्य अस्ति इति कृत्वा अतिव्याप्तिः स्यात् इति तद्वारणार्थं लिङ्गिविषयकत्वम् आवश्यकम् अत्र च यथा साध्यं न विषयः यथा हेतुर्न विषयः तद्वदेव साध्यस्यापि अभावरूपतया तदभावरूपस्य व्यतिरेकिणः विषयत्वात् साध्यस्य धूमाभावस्य विषयत्वं नास्ति इति कृत्वा अत्र अतिव्याप्तिर्वार्यते परन्तु इदं स्थलमासीत् यत्र हेतुः साध्यम् उभयमपि व्यतिरेकि परन्तु यादृशस्थले हेतुः अभावरूपः परन्तु हेतुः भावरूपः न उभयमपि भावरूपमस्ति तथापि लिङ्गाविषयकत्वं वर्णयितुं लिङ्गिविषयकत्वं यथाश्रुतं वर्णयितुं शक्यते लिङ्गाविषयकत्वमपि वर्णयितुं शक्यते हेतुस्तु अभावरूपः एव अस्ति तत्स्थलम् इदं जलं निस्नेहत्वप्रकारकप्रमाविषयत्वशून्यत्वात् इति स्थलं तर्हि जलत्वावच्छिन्नं साध्यते तर्हि भावरूपमेव साध्यमस्ति एवं निस्नेहत्वप्रकारकप्रमाविषयत्वशून्यत्वमस्ति हेतुः तर्हि निस्नेहत्वप्रकारकप्रमाविषयत्वमस्ति प्रतियोगी तद्भवति तत् केवलं जले एव भवति निस्नेहत्वप्रकारकप्रमाविशेष्यत्वं तदभावस्तु जलातिरिक्ते सर्वत्र वर्तते इति कृत्वा अयं सद्धेतुर्भव इदं व्यतिरेक उदाहरणमेव अस्ति व्यतिरेकव्याप्तिरेव अस्ति इदं प्रमाविषयत्वाभावः एवं स्नेहः इति पर्यवस्यति निस्नेहत्वप्रकारकप्रमाविशेषत्वाभावः न निस्नेहत्वप्रकारकप्रमाविषयत्वं जलातिरिक्तस्यैव भवति स्नेहाभावस्य तत्र प्रकारतया तत्प्रतियोगी निस्नेहत्वप्रकारकप्रमाविषयत्वाभावः
सः जले वर्तते इति कृत्वा अयं सद्धेतुर्भवति। अत्र उदाहरणवाक्यं यन्न जलं तन्निस्नेहत्वप्रकारकप्रमाविषयः इति उदाहरणवाक्यं भवति। व्यतिरेकी उदाहरणं तत्र हेतोः अभावरूपतया पुनः प्रतियोगितया व्यतिरेक्युदाहरणे तदभावः विषयीभूतः भवति इति कृत्वा निस्नेहत्वप्रकारकप्रमाविषयत्वाभावरूपः हेतुः विषयः नास्ति इति कृत्वा लिङ्गाविषयकत्वं वर्तते। परन्तु जलस्य तत्र यन्न जलम् इत्यत्र प्रतियोगितया जलरूपसाध्यस्य विषयत्वात् लिङ्गविषयकत्वमेव वर्तते इति कृत्वा अतिव्याप्तिः स्यादेव इति तद्वारणार्थं लिङ्गिविषयकत्वम् इत्यस्य साध्यवन् मुख्यविशेष्यकत्वम् इत्यर्थः वक्तव्यः। तर्हि केवलं साध्यं विषयः इति न वक्तव्यं विषयीभूतम् इति, परन्तु प्रतिज्ञाजन्यबोधे साध्यविशिष्टः पक्षः विषयीभूतः अस्ति इति कृत्वा साध्यवन् मुख्यविशेष्यकत्वरूपं लिङ्गविषयकत्वं प्रकृते विवक्षणीयम् इति। तथा सति प्रकृते साध्यवत् न जलम् इत्यत्र प्रतियोगितया जलस्यैव विषयत्वं वर्तते, न तु जलवतः इति कृत्वा साध्यवन् मुख्यविशेष्यकत्वं उदाहरणजन्यबोधस्य नास्ति इति कृत्वा तत्र अतिव्याप्तिर्न भवति इति वारणं। तर्हि अत्र शङ्का निस्नेहत्वप्रकारकप्रमाविषयत्वशून्यत्वपर्यन्तम् अनुधावनं मास्तु, निस्नेहशून्यत्वम् इत्येव हेतुर्भवतु, तथापि सद्धेतुरेव अस्ति अयं निस्नेहशून्यत्वं, परन्तु स्नेहाभावः इति अर्थः स्यात्। तथा सति पुनः भावरूपः एव हेतुर्वर्तते इति कृत्वा व्यतिरेक्युदाहरणे प्रतियोगिविधया स्नेहस्य भानं स्यादेव इति लिङ्गाविषयकत्वाभावादेव तत्र अतिव्याप्तिर्वारयितुं शक्यते इति कृत्वा इदं स्थलं लिङ्गिविषयकत्व इत्यस्य परिष्कारार्थं वर्णयितुं न शक्यते। अतः निस्नेहत्वप्रकारकप्रमाविषयत्वशून्यत्वपर्यन्तम् अनुधावनं कृतम्। अत्र च प्रतियोगितावच्छेदकतावच्छेदककोटौ स्नेहाभावस्य प्रवेशात् अग्रे यद्यपि भावरूपः प्रतियोगी अस्ति इति कृत्वा तदभावस्य प्रतियोगिस्वरूपत्वात् अभावः उदाहरणजन्यबोधे विषयः न भवति इति कृत्वा अतिव्याप्तिर्वार्यते इति। इतोपि अत्र एकं स्थलमस्ति, इदं द्रव्यं जलान्यत्वप्रकारकप्रमाविषयत्वशून्यत्वात् इति। तर्हि द्रव्यत्वावच्छिन्नं द्रव्यत्वं साध्यं जलान्यत्वप्रकारकप्रमाविषयत्वशून्यत्वं हेतुः। तर्हि जलान्यत्वप्रकारकप्रमाविशेष्यत्वं गुणादीनाम् एवञ्च जलातिरिक्तद्रव्यस्य भवति, परन्तु तत्प्रकारकप्रमाविषयत्वशून्यत्वं तु जलस्यैव वर्तते इति कृत्वा द्रव्यत्वावच्छिन्नेन सह व्याप्तिर्वर्णयितुं शक्यते इति सद्धेतुकम्। अत्रापि यन्न द्रव्यं तत् जलान्यत्वप्रकारकप्रमाविषयः इति उदाहरणवाक्यं। तस्यापि लिङ्गिविषयकज्ञानजनकवाक्यत्वं वर्तते इति कृत्वा अतिव्याप्तिः स्यात् इति। तर्हि स्थलद्वयं वर्तते, इदं जलं निस्नेहत्वप्रकारकप्रमाविषयत्वशून्यत्वात्, द्वितीयम् इदं द्रव्यं जलान्यत्वप्रकारकप्रमाविषयत्वशून्यत्वात् इति। तर्हि प्रथमं यत् इदं जलं निस्नेहत्वप्रकारकप्रमाविषयत्वशून्यत्वात् इति स्थले एव जलान्यत्वप्रकारकप्रमाविषयत्वशून्यत्वरूपः हेतुः स्वीकर्तुं शक्यते चेत् निस्नेहत्वप्रकारकप्रमाविषयत्वशून्यत्वपर्यन्तम् अनुधावनं कस्मात् इत्याशङ्कायाम् उच्यते। यत्र पक्षे जलत्वस्यैव सन्देहः वर्तते, तत्काले जलान्यत्वप्रकारकप्रमाविशेष्यत्वं तत्र भावस्य निश्चयः भवितुं नार्हति। अतः निस्नेहत्वप्रकारकप्रमाविषयत्वपर्यन्तम् अनुधावनं कृतं। तर्हि स्नेहः वर्तते परन्तु जलमस्ति न वा इति तु तस्य संशयः भवितुम् अर्हति इति कृत्वा जलत्वसन्देहदशायां हेतुनिश्चयः भवितुम् अर्हति इति। तर्हि तथापि इदानीं तर्हि द्रव्यमेव साध्यं भवतु, निस्नेहत्वप्रकारकप्रमाविशेष्यत्वशून्यत्वं हेतुर्भवतु इत्याशङ्कायां द्रव्यं जलरूपं द्रव्यमपि आद्यक्षणावच्छिन्नं निस्नेहः एव भवति इति कृत्वा तत्र उत्पत्तिकालावच्छिन्ने जले निस्नेहत्वप्रकारकप्रमाविशेष्यत्वमेव वर्तते इति कृत्वा भागासिद्धिः स्यात्
अतः निस्ने जलान्यत्वप्रकारकप्रमाविषयत्वशून्यत्वं रूपः हेतुरेव स्वीकृतः। जलत्वस्य तु उत्पत्तिकालेऽपि सत्वात् जलान्यत्वप्रकारकप्रमाविषयत्वशून्यत्वं तत्र जलत्वावच्छिन्ने वर्तते इति कृत्वा भागासिद्धरूपः दोषः न भवति इति एतत् स्थलद्वयं स्वीकृतम्। इदानीम् एतावता अस्माभिः लिङ्गाविषयकत्वम् इत्यस्य लिङ्गपदेन हेतुः इति अर्थं स्वीकृत्य तस्य परिष्कारः किं साध्यतावच्छेदकावच्छिन्न साध्यविषयता निरूपित पक्षतावच्छेदकावच्छिन्न पक्षविषयता बहिर्भूताया लिङ्गविषयता तच्छून्यत्वम् इति अर्थं स्वीकृत्य लिङ्गविषयकत्वम् इत्यस्य सार्थक्यं चिन्तितं। परन्तु यदि लिङ्ग इति पदस्य लिङ्गत्वम् इति अर्थः स्वीकृतश्चेत् लिङ्गत्वविशिष्टम् इत्युक्तं व्याप्तिविशिष्टं तत्र एकदेशः लक्षणया व्याप्तिरेव स्वीकर्तव्या तथा च व्याप्त्यविषयकत्वम् इति अर्थः लिङ्गाविषयकत्वम् इत्यनेन लभ्यते। तथा सति विशिष्टः इति वस्तुतः अर्थः वर्तते परन्तु शक्यार्थः लक्षणया यदि एकदेशः एव बुध्यते लिङ्गत्वम् इति अर्थः स्वीकृतश्चेत् एवं शक्य एवं लक्षणया उपस्थितम् एवं तर्हि लिङ्गत्वाविषयक एवं तर्हि व्याप्त्यविषयक लिङ्गविषयक ज्ञानजनक न्यायावयव वाक्यत्वम् इति लक्षणं स्यात्। एवं निगमनेऽपि वारणं भवति तत्रापि व्याप्तिविषयकत्वं तस्मात् तथा इत्यत्र पञ्चम्या व्याप्तिर्बुध्यते तज्ज्ञानज्ञाप्यः इत्यनेन। अतः उदाहरणादित्रिके अतिव्याप्तिर्वार्यते तावतापि हेतौ तु अतिव्याप्तिः स्यादेव यस्मात् हेतौ व्याप्तिविषयकत्वं नास्ति अतः तत्र अतिव्याप्तिवारणार्थम् इदानीं लिङ्गविषयकत्वम् इत्यस्य सार्थक्यं वर्णयितुं शक्यते। तर्हि हेतवतिव्याप्तिवारणार्थं लिङ्गविषयकत्वं सार्थकं। तर्हि इदानीं पूर्वं लिङ्गविषयकत्वम् इत्यस्य साध्यवद् मुख्यविशेषकत्वम् इत्यर्थः स्वीकृतः आसीत्। इदानीं तु केवलं साध्यविषयकत्वम् इति उच्यते चेदपि अतिव्याप्तिर्वारयितुं शक्यते हेतौ इति चेत् तावतापि पर्वतः वह्निमान् वह्निसामग्रीमत्वादिति स्थले हेतुजन्ये बोधे वह्निरूपसाध्यस्य विषयत्वात् लिङ्गविषयकबोधजनकत्वमेव तस्य व्याप्त्यविषयकलिङ्गविषयकबोधजनकत्वमेव वह्निसामग्रीमत्वादिति हेतुवाक्यजन्यबोधस्य वर्तते इति कृत्वा तत्र अतिव्याप्तिः स्यात्। एवं प्रतियोगितया धूमस्य धूमवान् धूमप्रागभाववत्वात् इत्यत्र तत्र साध्यविषयकत्वं वर्णयितुं न शक्यते इत्यत्र वर्णयितुं शक्यते एवं। अतः तत्र अतिव्याप्तिवारणार्थं तत्र लिङ्गविषयकत्वम् इत्यस्य इदानीम् अपरः परिष्कारः क्रियते। हेतुतावच्छेदकविषयतानिरूपित हेतुत्वविषयता बहिर्भूताया लिङ्गविषयता तत्शालित्वम् इति अर्थः स्वीक्रियते। तथा च प्रकृते वह्निसामग्रीमत्वादित्यत्र वह्नेः हेतुतावच्छेदककुक्षिप्रविष्टतया हेतुतावच्छेदकविषयतानिरूपित हेतुत्वविषयता बहिर्भूता साध्यविषयता नास्ति अपितु अन्तर्भूत एव साध्यविषयता वर्तते इति कृत्वा बहिर्भूत साध्यविषयता शालित्वं हेतुजन्यबोधस्य नास्ति तत् शून्यत्वमेव वर्तते इति कृत्वा तत्र अतिव्याप्तिर्भवितुं नार्हति इति वारणम्। अत्र इदानीं शङ्का इयं या हेतुतावच्छेदकविषयता निरूपित हेतुत्वविषयता इति विशिष्टविषयता स्वीकृता निरूप्यनिरूपकभावापन्ना तदपेक्षया हेतुतावच्छेदकविषयता भिन्नाया हेतुविषयता भिन्नाया हेतुत्वविषयता भिन्नाया साध्यविषयता इति साध्यविषयतायां भेदत्रयं निवेश्यैव प्रकृतेवारणं कर्तुं शक्यते। एवं अग्रे दूषणमस्ति परन्तु शङ्का यत् इदं भेदत्रयं निवेश्य वारणं कर्तुं शक्यते चेत् विशिष्टविषयता भेदः न निवेशनीयः तत्रापि परन्तु तत्रापि विनिगमनाविरहः भवेदेव किल। एवं तर्हि विपरीतमपि हेतुतावच्छेदक हेतुत्वविषयता निरूपित हेतुतावच्छेदकविषयता बहिर्भूताया इति रीत्या विनिगमनाविरहः स्यादेव।
अतः भेदत्रयमेव निवेशनीयम् इत्याशङ्कायाम् उच्यते। तत्र यादृशस्थले प्रकृतेव नाम पर्वतो वन्यमान् वन्यसामग्रीमत्वादित्यत्र ज्ञानभेदेन विषयता भेद अनङ्गीकर्तृमते वन्यविषयता हेतुतावच्छेदकविषयता रूप एव अस्ति इति कृत्वा तद्भेदः तत्र न स्यात् इति अव्याप्तिः स्यात्। प्रतिज्ञाजन्यः यः बोधः तत्र हेतुतावच्छेदकविषयता भिन्नविषयता शालित्वं नास्ति इति कृत्वा तत् लिङ्गविषयकत्वं वर्णयितुं न शक्यते। विषयताभेदो नास्ति इति मते किं? हेतुतावच्छेदकविषयता भिन्ना साध्यविषयता अप्रसिद्धा एवं। अतः किं भेदत्रयम् अथवा यत्र साध्यस्य हेतुरूपता हेतुत्वरूपता वा त्रिषु स्थलेषु अपि किं यत्र हेतुतावच्छेदकरूपता तत्र हेतुतावच्छेदकविषयता भिन्ना साध्यविषयता अप्रसिद्धा, यत्र हेतुरूपता तत्र हेतुविषयता भिन्ना साध्यविषयता अप्रसिद्धा, यत्र हेतुत्वरूपता यथा इदं हेतुत्वं तत्त्वेन प्रतीयमानत्वादित्यादिषु तत्र हेतुत्वविषयता भिन्ना साध्यविषयता अप्रसिद्धा इति कृत्वा भेदत्रयं निवेशयितुं न शक्यते, अपि तु विशिष्टविषयता भेदः एव निवेशनीयः इति। तर्हि इदानीम् अत्र शङ्का क्रियते हेतुतावच्छेदकविषयता विशिष्ट हेतुविषयता निरूपिता या हेतुत्वविषयता तद्बहिर्भूता या काचन विषयता तच्छून्यत्वमित्येव भवतु, कस्मात् विशिष्य साध्यविषयता शालित्वमिति शून्यत्वमिति न शालित्वम् इत्याशङ्कायां यतोहि अन्तर्भूता काचन साध्यविषयता भवति चेत् अतिव्याप्तिस्तु नैव भवति, बहिर्भूता साध्यविषयता नापेक्षते। प्रतिज्ञाजन्ये बोधे तु हेतुतावच्छेदकविशिष्ट हेतुविशिष्ट हेतुत्वविषयता बहिर्भूततया एव साध्यस्य विषयत्वम् अस्ति इति कृत्वा तत्र तु समन्वयः भवति, बहिर्भूता काचन विषयता अस्ति इति कृत्वा। परन्तु हेतुजन्ये बोधे न कापि विषयता एतादृशत्रितयविषयता बहिर्भूता इति कृत्वा बहिर्भूता या काचन विषयता तच्छालित्वम् उच्यते चेदपि हेतुजन्यबोधस्य मारणं कर्तुं शक्यते चेत् बहिर्भूता या साध्यविषयता इति कस्मात् निवेशनीयम् इत्याशङ्कायाम् उच्यते। तत्र यदि हेतुतावच्छेदकविषयता निरूपित हेतुविषयता निरूपित हेतुत्वविषयतान्तर्भूता या साध्यविषयता तद् बहिर्भूता या विषयता इति रीत्या उच्यते चेत् पुनः हेतवती व्याप्तिः स्थिर एव स्यात्। कस्मादित्युक्तौ इदानीं प्रकृते वन्यसामग्रीमत्वादित्यत्र हेतुतावच्छेदकविषयता निरूपित हेतुविषयता निरूपित हेतुत्वविषयतान्तर्भूता साध्यविषयता वन्यविषयता वर्तते, तद् बहिर्भूता इदानीं विषयता या काचन हेतुत्वादिविषयताः भवन्ति तत् शालित्वमेव वर्तते, शून्यत्वं नास्ति इति कृत्वा तत् शालित्वमेव वर्तते इति कृत्वा अतिव्याप्तिः स्यात्। अतः तद्वारणार्थं बहिर्भूता या साध्यविषयता तत् शालित्वमिति वक्तव्यं। तर्हि इदानीं यदि अन्तर्भूता साध्या विषयता इति विवक्षितम् अस्ति चेत् बहिर्भूता या साध्या विषयता इत्येव निवेशनीयं, नापेक्षते चेत् उभयत्र न निवेशनीयं। बहिर्भूतसाध्यविषयता न लभ्यते वन्यसामग्रीमत्वादित्यत्र बहिर्भूता साध्यविषयता नास्ति वन्यसामग्री इति एवम् इति कृत्वा बहिर्भूता या साध्यविषयता तत्शालित्वं हेतुजन्यबोधस्य वर्णयितुं न शक्यते इति कृत्वा नातिव्याप्तिः इति प्रकृते साध्य इति यद् दत्तं वर्तते नाम बहिर्भूता या साध्यविषयता इति तत् अन्तर्भूता साध्यविषयता इति अस्ति इति मत्वा एव बहिर्भूता या साध्यविषयता इति पदम् अस्ति इति चिन्तितं। परन्तु इदानीं यत्र हेतोः क्वचित् प्रवेशः अस्ति तत्र वर्णयितुं शक्यते वह्निमान् धूमादित्यादिषु स्थलेषु अन्तर्भूता साध्यविषयता एव अप्रसिद्धा, हेतुतावच्छेदकविषयता निरूपित हेतुविषयता निरूपित हेतुत्वविषयतान्तर्भूता साध्यविषयता अप्रसिद्धा इति कृत्वा तद्भिन्ना विषयता साध्यविषयता इत्यनेन वर्णयितुं न शक्यते इति असम्भवः स्यात्, न अव्याप्तिः स्यात्। अतः उच्यते तत्र शब्दभेदेन लक्षणभेदेपि श्रमः नास्ति, लक्ष्यभेदेन लक्षणे भेदे बाधकं नास्ति। अतः प्रकृते यादृशस्थले अन्तर्भूता विषयता अप्रसिद्धा तत्र लिङ्गविषयकत्वं यथाश्रुतमेव परिष्कर्तव्यं, यतोहि तत्र हेतुजन्ये बोधे क्वचिदपि साध्यस्य भानं नास्ति इति कृत्वा तथैव यथाश्रुतादेव वारणं कर्तुं शक्यते। यदि च अनुगमः अपेक्षते
तथा सति बहिर्भूतसाध्यविषयतायां यादृशविषयता शालित्वं बोधे निवेशनीयमस्ति तादृशविषयतायां हेतुतावच्छेदकविषयता निरूपित हेतुविषयता निरूपित हेतुत्वविषयतान्तर्भूतत्वम् अथ च साध्ययत्वम् एतदुभयाभावः वक्तव्यः। तथा च या विषयता साध्यया सा यदि अन्तर्भूतापि अस्ति चेत् तादृशी नापेक्षते। तर्हि उभयाभाववती विषयता एव प्रतिज्ञाजन्ये अथवा लक्षणे प्रवेशनीया। लिङ्गिविषयता विषयकत्वम् इति यद् विशेषणं वर्तते तत्र किञ्चित् विषयता शालित्वम् इति मुख्यं विशेष्यमस्ति। सा विषयता इदानीं साध्यया अथ च अन्तर्भूता एतदुभयं तत्र नापेक्षते। एकाभावप्रयुक्त उभयाभावः अस्ति चेत् उपपादयितुं शक्यते इति। तर्हि यादृशहेतौ अन्तर्भूता साध्यया विषयता तत्र विषयतायाम् उभयाभावः न लभ्यते इति कृत्वा उभयाभाववद् विषयताशालित्वं नास्ति इति कृत्वा अतिव्याप्तिर्वारयितुं शक्यते। एवञ्च वह्निमान्धूमादित्यत्रापि समन्वयः भवति। तत्रापि सा हेतुवाक्य प्रतिज्ञाजन्यबोधेया साध्यया विषयता सा अन्तर्भूता नास्ति इति कृत्वा अन्तर्भूतत्वम् अथ च साध्यत्वम् एतदुभया अन्तर्भूतत्वाभावप्रयुक्तः एतदुभयाभावः वर्णयितुं शक्यते इति कृत्वा अनुगतम् एतादृशं लक्षणं कर्तुं शक्यते। भूतत्वाभावप्रयुक्तः एतदुभयाभावः एतदुभयाभाववती या साध्यया विषयता या काचन तद्वत्वमादाय वह्निमान्धूमादित्यत्र पर्वतवह्निमान् इति प्रतिज्ञायां समन्वयः कर्तुं शक्यते इति सर्वत्रापि अनुगतं लक्षणं परिष्कर्तुं शक्यते इति चिन्तितम्। इदानीम् इदं यद् हेतुतावच्छेदकविशिष्ट हेतुतावच्छेदकविषयता निरूपित हेतुविषयता निरूपित हेतुत्वविषयतान्तर्भूताया साध्यविषयता तद्भिन्नाया इति परिष्कारः कृतः। तत्र हेतुतावच्छेदकविषयता निवेशस्य सार्थक्यं तु वह्निमान् वह्निसामग्रीमत्वात् इत्यत्र दृष्टं, परन्तु हेतुविषयतायाः तत्र अन्तर्भावः कस्मात् इत्याशङ्कायाम् उच्यते इदं अयं हेतुः तत्त्वेन प्रतीयमानत्वात् इति स्थलमस्ति। तर्हि लिङ्गिविषयकत्वम् इत्यस्य सार्थक्यं तु हेतवतिव्याप्तिवारणार्थमेव अस्ति। तर्हि हेतुः इदानीं तादात्म्येन साध्यमस्ति। स्थलम् अयं हेतुः तत्त्वेन प्रतीयमानत्वात् हेतुत्वेन प्रतीयमानत्वात् इति साध्यं तादात्म्येन हेतुरेव। तर्हि यः तत्त्वेन प्रतीयमानत्वरूपः हेतुः सोऽपि इदानीं हेतुत्वविशिष्टः अस्ति इति कृत्वा साध्यतावच्छेदकाक्रान्तः वर्तते। तर्हि हेतुजन्ये बोधे हेतुतावच्छेदकविषयता भिन्नाया हेतुत्वविषयता भिन्ना साध्यया विषयता तत्त्वेन प्रतीयमानत्वरूप हेतुनिष्ठा विषयता तस्यापि साध्यतावच्छेदकाक्रान्तत्वात् तद्विषयत्वमेव वर्तते इति कृत्वा हेतुजन्ये बोधे अतिव्याप्तिः स्यात् इति। अतः उच्यते तद्वारणार्थं हेतुविषयताभेदः अपि निवेशनीयः। तर्हि इदानीं पुनः विशिष्टविषयताभेदः भवति। हेतुतावच्छेदकविषयता निरूपित हेतुविषयता निरूपित हेतुत्वविषयता भिन्नाया साध्यविषयता तच्छालित्वं तु हेतुजन्यबोधस्य नास्ति इति कृत्वा अतिव्याप्तिर्वार्यते। परन्तु अत्र शङ्का हेतुजन्ये बोधे हेतुत्वविशिष्टस्य हेतोः तत्त्वेन प्रतीयमानत्वरूपस्य यद्यपि विषयत्वं वर्तते तथापि हेतुत्वेन नास्ति, परन्तु तत्त्वेन प्रतीयमानत्वेन रूपेण वर्तते इति कृत्वा प्रतीयमानत्वेन रूपेण वर्तते इति कृत्वा साध्यतावच्छेदकरूपेण अभानात् तत्र तादृशविषयताभेदनिवेशापेक्षया हेतुतावच्छेदकावच्छिन्नविषयताशालित्वं निवेश्यैव अतिव्याप्तिर्वारयितुं शक्यते इति चेत् साध्यतावच्छेदकावच्छिन्नत्वनिवेशे सति इदानीं यः पूर्वम् अस्माभिः हेतुतावच्छेदकविषयताभेदः निविष्टः तत्र विशिष्टविषयताभेदः निवेशनीयः इति चिन्तितं तन्निवेशयितुं न शक्यते, यतोहि हेतुविषयताभेदस्य इदानीं निवेशः नास्ति। तर्हि इदानीं हेतुतावच्छेदकविषयता भिन्नाया हेतुत्वविषयता भिन्नाया साध्यतावच्छेदकावच्छिन्ना विषयता तच्छालित्वम् इति गुरुभूतः निवेशः स्यात्
तदपेक्षया हेतुविषयता भेदनिवेशे विशिष्टभेदः एव निवेशयितुं शक्यते इति कृत्वा हेतुविषयता भेदः एव निवेशनीयः न तु विषयतायां साध्यतावच्छेदकावच्छिन्नत्वम् इति कृत्वा पुनः साध्यता हेतुतावच्छेदकविषयता निरूपित हेतुविषयता निरूपित हेतुत्वविषयता बहिर्भूता इति रीत्यैव निवेशः एवञ्च पूर्वं चिन्तितरीत्या हेतु भेदत्रितयमपि निवेशयितुं न शक्यते यादृशस्थले साध्यस्य हेतुतावच्छेदकादिषु प्रवेशः तत्र तस्य असङ्ग्रहाय नाम तत्र अव्याप्तिः स्यात् इति कृत्वा पृथक् तु निवेशः कर्तुं न शक्यते विशिष्टविषयता बहिर्भावः एव निवेशनीयः हेतुविषयतायाः अनिवेशे तु विशिष्टविषयता बहिर्भावः कर्तुं न शक्यते अतः अवश्यक्लुप्तं तु विशिष्टविषयता बहिर्भावः तेनैव यदि अयं हेतुः इत्यत्र वारणं कर्तुं शक्यते चेत् साध्यतावच्छेदकावच्छिन्नत्वं विषयतायां न दातव्यम् इति लाघवमेव अस्ति एवञ्च हेतुत्वविषयताभेदनिवेशस्य सार्थक्यम् इदं हेतुत्वं तत्त्वेन प्रतीयमानत्वात् इत्यत्र तादात्म्येन हेतुत्वसाध्यकं तत्त्वेन प्रतीयमानत्वहेतुकं स्थलं तत्र हेतुजन्ये बोधे हेतुत्वं विषयः वर्तते इति कृत्वा अतिव्याप्तिः स्यात् अतः हेतुत्वविषयता बहिर्भूत विशिष्टविषयतायां हेतुत्वविषयतायाः अपि निवेशः कर्तव्यः तथा च इदानीं तत्र हेतुत्वविषयता अन्तर्भूतविषयता एव अस्ति बहिर्भूतविषयता नास्ति इति कृत्वा तत्र अतिव्याप्तेः वारणं कर्तुं शक्यते इति अत्र यत् स्थलं चिन्तितम् अयं हेतुः तत्त्वेन प्रतीयमानत्वात् तत्र इतोपि अन्यानि स्थलानि लभ्यन्ते यत्र हेतुनिष्ठः व्यापकधर्मः यत्र साध्यतावच्छेदकतया प्रविष्टः यथा इदं प्रमेयम् अभिधेयत्वात् इत्यादिषु स्थलेषु अभिधेयत्वस्यापि प्रमेयत्वात् प्रमेयत्वरूपसाध्यतावच्छेदकावच्छिन्नत्वं तस्यापि वर्तते इति कृत्वा हेतुजन्ये बोधे अभिधेयत्वरूपप्रमेयस्य साध्यस्य विषयत्वमेव अस्ति इति कृत्वा लिङ्गविषयकत्वम् अस्ति इति कृत्वा अतिव्याप्तिः स्यात् तद्वारणार्थमपि हेतुविषयताभेदनिवेशस्य सार्थक्यं वक्तुं शक्यते इति तर्हि इदानीं चिन्ता यत् पूर्वं लिंग अविषयकत्वम् इत्यस्य साध्य हेतुवन् मुख्य लिंगविषयकत्वम् इत्यस्य साध्यतावच्छेदकावच्छिन्न विषयता विशिष्ट पक्षतावच्छेदकावच्छिन्न विषयता बहिर्भूताया लिंगविषयता तत्शून्यत्वम् इति अर्थं स्वीकृत्य लघुभूतं साध्यवन् मुख्यविशेष्यकत्वरूपं लिंगविषयकत्वम् उक्त्वा यदि उपपादयितुं शक्यते चेत् लिंगाविषयकत्वम् इत्यत्र लिंगपदेन लिंगत्वपर्यन्तम् अनुधावनं कृत्वा क्रियते चेत् लिंगी विषयकत्वम् एतादृशं विशिष्टभेदघटितं वक्तव्यं भवति इति कृत्वा गौरवम् अतः लिंगविषयकत्वं नाम बहिर्भूतविषयता शून्यत्वम् इत्येव वक्तव्यम् अलिङ्गाविषयकत्वम् एवञ्च लिङ्गिविषयकत्वं साध्यवन् मुख्यविशेषकत्वरूपमेव विषयकत्वरूपमेव वक्तव्यं कस्मात् गुरुतरम् इति चेत् तत्पक्षे यद्यपि वह्निमान् वह्निसामग्रीमत्वात् अथवा अयं हेतुः तत्त्वेन प्रतीयमानत्वात् इत्यादिषु स्थलेषु हेतुजन्ये बोधे इदं साध्यवन् मुख्यविशेषकत्वं नास्ति यतोहि वह्निसामग्रीमत्वात् इत्यत्र वह्निः साध्यं तद्वतः भानं नास्ति वह्निसामग्रीमत्वात् इति हेतुजन्ये बोधे वह्निमतः भानं नास्ति अपि तु केवलं वह्नेरेव इति कृत्वा साध्यवन् मुख्यविशेषकत्वम् उच्यते चेत् तत्र अतिव्याप्तेः वारणं कर्तुं शक्यते साध्यवद्विषयकत्वमेव नास्ति एवं नाम सामान्यतः एव वारणं कर्तुं शक्यते एवञ्च अयं हेतुः तत्त्वेन प्रतीयमानत्वात् इत्यत्रापि हेतुमतः पुनः भानं नास्ति इति कृत्वा तत्रापि वारणं कर्तुं शक्यते परन्तु इदं हेतुत्वं तत्त्वेन प्रतीयमानत्वात् इत्यत्र तु अतिव्याप्तिः स्यात् कस्मात् इत्युक्तौ तादात्म्येन हेतुत्वसाध्यकम् इदं स्थलं वर्तते तर्हि हेतुत्वं हेतुजन्ये बोधे विशेष्यतया भासते इति कृत्वा तादात्म्येन हेतुत्वमद्विषयकत्वं तस्य अस्ति विशेष्यतया हेतुत्वं तत्त्वेन प्रतीयमानत्वनिष्ठम् इत्याकारकः हेतुजन्यः बोधः पञ्चम्यर्थ मुख्यविशेषकः एवं भानमस्ति तच्च तादात्म्येन हेतुत्ववत् इति कृत्वा साध्यवन् मुख्यविशेषकत्वम् उच्यते चेत् अत्र अतिव्याप्तिः स्यादेव तादात्म्येन हेतुः खलु साध्यः
इदं हेतुत्वं तत्त्वेन प्रतीयमानत्वात् इदं हेतुत्वं साध्यं वा एवं तादात्म्येन तत्त्वेन प्रतीयमानत्वं हेतुः तर्हि हेतुजन्यबोधस्तु तत्त्वेन प्रतीयमानत्वनिष्ठं हेतुत्वं तत्त्वेन प्रतीयमानत्वनिष्ठम् इति बोधः साध्यवद्विषयकत्वमपि अस्ति। साध्यवद्विशेषकत्वं वर्तते इति कृत्वा अतिव्याप्तिः स्यात्। तत्र यद्यपि वारणं तन्निष्ठप्रकारतानिरूपितविशेष्यताशालित्वं साध्यनिष्ठप्रकारतानिरूपितविशेष्यताशालित्वम् उच्यते चेदपि भवति, यतोहि हेतुत्वं तत्त्वेन प्रतीयमानत्वनिष्ठं दोषवारणं भवति इति वा एवं, यतोहि हेतुत्वनिष्ठप्रकारतानिरूपितविशेष्यता पुनः तत्रैव न वर्तते हेतुजन्यबोधे। हेतुत्वं तत्त्वेन प्रतीयमानत्वनिष्ठम् इत्याकारकः यः हेतुवाक्यजन्यः बोधः तत्र हेतुत्वनिष्ठप्रकारतानिरूपितविशेष्यता नास्ति एवं, पुनः प्रकारता नास्ति इति कृत्वा वारणं कर्तुं शक्यते इति। यद्यपि पूर्वं साध्यवन् मुख्यविशेषकत्वम् इति आसीत् वस्तुतन्त्रमादाय, इदानीं तु साध्यनिष्ठप्रकारतानिरूपितविशेष्यताशालित्वम् इति उच्यते। अत्र तु तन्निष्ठा निरूपिता विशेष्यता पुनः हेतुत्वे नास्ति, हेतुत्वनिरूपिता इति कृत्वा तत्र अतिव्याप्तिर्न भवति। यद्यपि तथापि इदं हेतुत्वत्ववत् स्वरूपसम्बन्धेन इदानीं हेतुत्वत्वं साध्यते। तादृशस्थले तु हेतुजन्ये बोधे हेतुत्वत्वनिष्ठप्रकारतानिरूपितविशेष्यता हेतुत्वे वर्तते अथवा विशेष्यताशालित्वमेव वर्तते इति कृत्वा इदं हेतुत्वं इदं हेतुत्वत्ववत् स्वरूपसम्बन्धेन तत्त्वेन प्रतीयमानत्वात् इति हेतुः स्वीकृतः। तत्र हेतुजन्ये बोधे इदानीं हेतुत्वं तु सर्वत्र भासते हेतुजन्ये बोधे, तच्च पुनः स्वरूपसम्बन्धेन हेतुत्वप्रकारेण भासते इति कृत्वा हेतुत्वनिष्ठप्रकारतानिरूपितविशेष्यताशालित्वं हेतुजन्यबोधस्य वर्तते इति कृत्वा अतिव्याप्तिः स्यादेव। एवञ्च इतोपि एकं स्थलं ज्ञानं निरूपितत्वसम्बन्धेन जन्यतावत् तत्त्वेन प्रतीयमानत्वात् इत्यादिषु इत्यत्रापि पुनः हेतुजन्यबोधे अतिव्याप्तिः स्यात्। यतोहि पञ्चम्यर्थः जन्यज्ञानविषयत्वं तत्र प्रकृतेः इत्युक्तौ हेतुवाचकशब्दस्य तज्ज्ञाने लक्षणा स्वीकृता, तर्हि जन्यज्ञानविषयत्वरूपपञ्चम्यर्थे न जन्यत्वावच्छिन्नं पक्षः, जन्यत्वावच्छिन्नं पक्षः तत्र निरूपितत्वसम्बन्धेन ज्ञानं साध्यते। तादृशस्थले अतिव्याप्तिः तत्र धूमात् अथवा धूमात् इति यदि पदप्रयोगं स्वीकुर्मश्चेत् धूमात् पञ्चम्या जन्यज्ञानविषयत्वं बुध्यते, तत्र जन्यत्वे निरूपितत्वसम्बन्धेन प्रकृत्यर्थः यः धूमज्ञानं लक्षणया तस्य अन्वयः। तर्हि धूमज्ञानजन्यज्ञानविषयत्वम् इति धूमादिति वाक्यात् लभ्यते। तथा च जन्यत्वावच्छिन्नपक्षकस्थले निरूपितत्वसम्बन्धेन ज्ञानसाध्यके हेतुजन्यबोधमादाय हेतवतिव्याप्तिः स्यात्। तत्र हेतुजन्ये बोधे ज्ञाननिष्ठप्रकारता निरूपित जन्यत्वावच्छिन्नविषयताशालित्वमेव वर्तते। जन्यं निरूपितत्वसम्बन्धेन ज्ञानत्वम् इति ईश्वरानुमानं वा? ईश्वरानुमानं खलु तत् इति अपेक्षा नास्ति। जन्यं ज्ञानवत् वा? एवं जन्यं ज्ञानजन्यम् इत्यर्थः। एवम् इदानीं जन्यं निरूपितत्वसम्बन्धेन ज्ञानवत् इदानीं वह्निज्ञानं धूमज्ञानजन्यमस्ति। तत्र वह्निज्ञाननिरूपिताया जन्यता तादृशजन्यतायां निरूपितत्वसम्बन्धेन धूमज्ञानम् अन्वेते इति धूमादिति वाक्यात् बोधः जायते। तदिदानीम् अनुमितौ परिष्कृतं। तर्हि इदानीं तत्र हेतुजन्ये बोधेपि जन्यत्वावच्छिन्नाया विषयता सा ज्ञानरूपसाध्यनिष्ठप्रकारता निरूपिता एव वर्तते इति कृत्वा तच्छालित्वं वर्तते इति अतिव्याप्तिः स्यात् इति तद्वारणा इति तत्र अतिव्याप्तिः स्थिरैव स्यात्। साध्यवत् मुख्यविशेषकत्वम् इत्यस्य कथञ्चित् परिष्कारः कृतश्चेदपि
अतः तत्पक्षेपि लिङ्गविषयकत्वम् इत्यस्य उक्तरीत्या हेतुतावच्छेदकावच्छिन्नविषयता निरूपित हेतुविषयता निरूपित हेतुत्वविषयता बहिर्भूता या साध्यविषयता तच्छालित्वम् इत्येव परिष्कारः कर्तव्यः भवति, न तु पूर्वोक्तरीत्या साध्यवन्मुख्यविशेषकत्वमिति। अतः लक्षणमुक्तं लिङ्गत्वाविषयकत्वे सति लिंगे विषयकमित्युक्तौ हेतुतावच्छेदकावच्छिन्न विषयता निरूपित हेतुविषयता निरूपित हेतुत्व विषयता बहिर्भूता या लिंग विषयता तच्छालीय ज्ञानं तज्जनक न्यायावयव वाक्यत्वम् इति प्रतिज्ञायाः लक्षणं चिन्तितम्।